गणेशाय नमः। आर्या दुर्गाभिधाना हिमनगदुहिता शङ्करार्धासनस्था माता षाण्मातुरस्याखिल जनविनुता संस्थिता स्वासनिग्रे गीता गन्धर्वसिद्धैर्विरचितबिरुदैर्याखिलाङ्गेषु पीता संविता भक्तवृन्दैरतिशुभचरिता देवता नः पुनातु। मातस्त्वां साम्बपत्नीं विदुरखिलजना वेदशास्त्रात्रयेण नाहं मन्ये तथा त्वां मयि हरिदयितामम्बुजैकासनस्थां नित्यं पित्रा सदेशे निजतनुजनिता स्थाप्यते प्रेमभावात् एतादृश्यानुभूत्यो दधितटसविधे संस्थितां तर्कयामि। नासिदालोकिता त्वत्तनुरति रुचिराद्यावधीत्यात्मदृष्ट्या लोकोक्त्या मे भ्रमोऽभूत् सरसिजनिलये नामयुग्माक्षरार्थात् सोऽयं सर्वो निरस्तस्तव कनकमयी मूर्तिमालोक्य सद्य सापर्णा स्वर्णवर्णार्णव तनुजनितेन श्रुत्वा नापि दृष्ट्वा श्रीसूक्तोक्ताद्यमन्त्रात् कनकमयतनुस्वर्णकञ्जोच्चहारा सारालोकत्रयान्तर्भगवति भवतीत्येवम् एवागमोक्तम् तन्नामोक्ताक्षरार्थात् कथमैवि तथं स्यात् सरिन्नाथ कन्ये दृष्टार्थे व्यर्थतर्को ह्यनयपथगतिं सूचयत्यर्थदृष्ट्या। तन्वस्ते मातरस्मिन् जगति गुणवशाद्विश्रुतस्तिस्र एव काली श्रीर्गीश्च तासां प्रथममभिहिता कृष्णवर्णा ह्यपर्णा लक्ष्मीस्तु स्वर्णवर्णा विशदतनुरथो भारती चेदमूषु स्वच्छा नूनापि कृष्णा भगवति भवती श्रीरसीत्येव सिद्धम्। नामाद्यायाः स्वरूपं कनकमयमिदं मध्यमायाश्च यानमन्त्यायाः सिंहरूपं त्रितयमपि तनौ धारयन्त्यास्तवेदृक् दृष्ट्वा नूत्नैव सर्वा व्यवहृति सरणीरिन्दिरे चेदतर्क्या त्वामाद्यां विश्ववन्द्यां त्रिगुणमयतनुं चेतसा चिन्तयामि। त्वद्रूपज्ञानकामा विविधविधसमाक्लुप्ततर्कैरनेकैर्नो शक्ता निर्जरास्ते विधिहरिहरसंज्ञा जगद्वन्द्यपादा का शक्तिर्मे भवित्री जलनिधितनये ज्ञातुमुग्रं तवेदं रूपं नाम्ना प्रभावादपि विततफलो मे बभूव प्रयत्नः। हस्त्वं बत्वयनेकैरशुभशुभतरैः कल्पितैरम्बतर्कैरद्याहं मन्दबुद्धिः सरसिजनिलये सापराधोऽस्मि जातः। तस्मात् त्वत्पादपद्मद्वय नमितशिरा प्रार्थयाम्येतदेव क्षन्तव्यो मे पराधो हरिहरदयिते भेदबुद्धिर्न मेऽस्ति। आर्या दुर्गाष्टकमिदम् अनन्तकविना कृतं तव प्रीतिकरं भूयादित्यभ्यर्थनमम्बिके। ॐ अस्य श्री अर्गलास्तोत्रमहामन्त्रस्य विष्णुऋषिः अनुष्टुप्छन्दः श्रीमहालक्ष्मी देवता श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ
ఓం నమశ్చండికాయై నమః. మార్కండేయ ఉవాచ ఓం జయత్వం దేవి చాముండే జయ భూతాపహారిణి జయ సర్వగతే దేవి కాళరాత్రి నమోస్తుతే. జయంతి మంగళా కాళీ భద్రకాళీ కపాలిని దుర్గా శివా క్షమా ధాత్రి స్వాహా స్వధా నమోస్తుతే. మధుకైటభ విధ్వంసి విధ్రాతృవరదే నమః. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. మహిషాసుర నిర్నాసి భక్తానాం సుఖదే నమః. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. ధూమ్రనేత్రవధే దేవి ధర్మకామార్థదాయిని. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. రక్తబీజవధే దేవి చండముండ వినాశిని. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. నిశుంభ శుంభ నిర్నాసి త్రైలోక్య శుభదే నమః. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. వందితాంఘ్రియుగే దేవి సర్వసౌభాగ్యదాయిని. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. అంచిత్య రూపచరితే సర్వశత్రు వినాశిని. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. నతవ్యః సర్వదా భక్త్యా చాపర్ణే దురితాపహే. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. స్తువద్భ్యో భక్తిపూర్వం త్వాం చండికే వ్యాధినాశిని. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. చండికే సతతం యుద్ధే జయంతి పాపనాశిని. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. దేహి సౌభాగ్యమారోగ్యం దేహి దేవి పరం సుఖం. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. విధేహి దేవి కళ్యాణం విధేహి విపులాం శ్రియం. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. విధేహి ద్విషతాం నాశాం విదేహి బలముచ్చకైః. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. సురాసుర శిరోరత్న నిగృష్ణ చరణాంబికే. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. విద్యావంతం యశస్వంతం లక్ష్మీవంతం చ మాం కురు.
रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि प्रचण्ड दोर्दण्ड दैत्यदर्पनिषूदिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्ड दैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणीपति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि भक्तजनोद्धामदत्तानन्दोदयाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि भार्यां मनोरमां देहि मनोवृत्तानुसारिणी रूपं देहि जयं देहि यशो देहि द्विषो जहि तारिणि दुर्ग संसार सागरस्याचलोद्भवे रूपं देहि जयं देहि यशो देहि द्विषो जहि इदं स्तोत्रं पठेत्वा तु महास्तोत्रं पठेन्नरः सप्तशतीं समाराध्य वरमाप्नोति दुर्लभम् सप्तशतीं समाराध्य वरमाप्नोति दुर्लभम् श्रीभैरव उवाच शृणु देवी जगन्माता ज्वालादुर्गां ब्रवीम्यहं कवचं मन्त्रगर्भं च त्रैलोक्यविजयाभिधम् अप्रकाश्यं परं गुह्यं न कस्य कथितं मया विना मुना न सिद्धिः स्यात्कवचेन महेश्वरी अवक्तव्यमदातव्यं दुष्टया साधकाय च निन्दकायान्यशिष्याय न वक्तव्यं कदाचन श्रीदेव्युवाच त्रैलोक्यनाद वद मे बहुधा कथितं मया स्वयं त्वया प्रसादोऽयं कृतस्नेहेन मे प्रभो श्रीभैरव उवाच प्रभाते चैव मध्याह्ने सायङ्कालेऽर्धरात्रके कवचं मन्त्रगर्भं च पठनीयं परात्परम् मधुना मत्समांसादि मोदकेन समर्चयेत् देवतां परया भक्त्या पठेत् कवचमुत्तमम्
ॐ ह्रीं मे पातु मूर्धानं ज्वालद्वक्षरमातृका ॐ ह्रीं श्रीमेवतात् फालं त्र्यक्षरी विश्वमातृका ॐ ऐं क्लीं सौः मम व्यात्सा देवी माया भ्रुवो मम ॐ अं आं इं ईं हुस्सौः पायन्नेत्रा मे विश्वसुन्दरी ॐ ह्रीं ह्रीं सौः पुत्रनासां ॐ कर्णौ च मोहिनी कं क्रूं लं लूं सौः मे बालापायद्गण्डौ च चक्षुषी ॐ ऐं ॐ ॐ सदा व्यान्ने मुखं श्रीभगरूपिणी अं ॐ ह्रीं क्लीं सौः प्रायद्गलं मे भगधारिणी कं खं गं घं हौः स्कन्दौ मे त्रिपुरेश्वरी डं चं छं जं सौं वक्षपायाच्च बैन्दवेश्वरी भ्रूं ञं तं ठं सौं ऐं क्लीं हूं ममाव्यात्सा भुजान्तरम् डं डं णं तं स्तने पायाद्भेरुण्डा मम सर्वदा यं दं धं नं कुक्षिं पायान्महिरीं श्रीं पराजया पं फं बं श्रीं ह्रीं सौः पार्श्वं मृडानी पातु मे सदा भं मं यं रं श्रीं सौं लं मं नाभिं मे पातु कन्यका शं शं सं हं सदा पातु गुह्यं मे गुह्यकेश्वरी वृक्षं पातु सदा लिङ्गं ह्रीं श्रीं लिङ्गनिवासिनी ऐं क्लीं सौः पातु मे म्रेढं पृष्ठं मे पातु वारुणी ॐ श्रीं ह्रीं क्लीं हूं सौं पातु ऊरू मे पात्वमा सदा ॐ ऐं क्लीं सौः यां वात्याली जङ्घे पायात् सदा मम ॐ श्रीं सौः क्लीं सदा पायाज्ञानुनीकुलसुन्दरी ॐ श्रीं ह्रीं हुं कूवली च गुल्फो ऐं श्रीं मामवतु ॐ श्रीं ह्रीं क्लीं ईं सौः पायात् कुण्ठी क्लीं ह्रीं श्रौं मे तलम् ॐ प्रीं श्रीं पादौ सौः पायाद् ह्रीं श्रीं क्रीं कुत्सिता मम ॐ ह्रीं श्रीं कुटिला ह्रीं क्रीं पादपृष्ठं च मेवतु ॐ श्रीं ह्रीं श्रीं च मे पातु पादस्था अङ्गुली सदा ॐ ह्रीं सौं ऐं कुहुः
मज्जां ॐ श्रीं कुन्ती मामवतु रक्तं कुम्भेश्वरी ऐं क्लीं सुक्तं पायच्च कूचरी पातु मेऽङ्गानि सर्वाणि ॐ ह्रीं श्रीं क्लीं ऐं सौं सदा पादादिमूर्धपर्यन्तं ह्रीं क्रीं श्रीं कारुणी सदा मूर्धादिपादपर्यन्तं पातु क्लीं श्रीं कृतिमर्मा ऊर्ध्वं मे पातु ब्रां ब्राहिम् अधं श्रीं शाम्भवी मम दुं दुर्गा पातु मे पूर्वे वां वाराही शिवालये ह्रीं क्रीं हूं श्रीं च मां पातु उत्तरे कुलकामिनी नारसिंही सौं ऐं क्लीं वायव्ये पातु मां सदा ॐ श्रीं क्रीं ऐं च कौमारी पश्चिमे पातु मा सदा ॐ ह्रीं श्रीं निवृतौ पातु मातङ्गी मां शुभङ्करी ॐ श्रीं ह्रीं क्लीं सदा पातु दक्षिणे भद्रकालिका ॐ श्रीं ऐं क्लीं सदाग्नेया मुग्रतारा तदावतु ॐ वं दशदिशो रक्षेन्मां ह्रीं दक्षिणकालिका सर्वकालं सदा पातु ऐं सौः त्रिपुरसुन्दरी मारीभये च दुर्भिक्षे पीडायां योगिनी भये ॐ ह्रीं श्रीं त्यक्षरी पातु देवी ज्वालामुखी मम इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं त्रैलोक्यविजयं नाम मन्त्रगर्भं महेश्वरी अस्य प्रसादादिसोऽहं भैरवाणं जगत्त्रये सृष्टिकर्तापहर्ता च पठनादस्य पार्वती कुङ्कुमेन लिखेद्भुर्जे असवेन स्वरेतसा स्तम्भयेदखिलान् देवान् मोहयेदखिला प्रजा मारयेदखिलान् शत्रून् वसयेदपि देवता बाहौ धृत्वा चरेद्युद्धें शत्रून् जित्वां गृहं व्रजेत् पोते रणे विवादे च कारायां रोगपीडने ग्रहपीडादिकालेषु पठेत् सर्वं शमं व्रजेत् इतीदं कवचं देवी मन्त्रगर्भं सुरार्चितं यस्य कस्य न दातव्यं विनाशिष्याय पार्वती मासेनैकेन भवेत् सिद्धिर्देवानां या च दुर्लभा पठेन्मासत्रयं मर्त्यो देवी दर्शनमाप्नुयात् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम् तामग्निवर्णां तपसा ज्वलन्तीं
वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः। देवीमम्बामजनयन्त देवस्तां विश्वरूपां पशवो वदन्ति सा नो मन्द्रेषु मूर्जन्दुहाना धेनुर्वागस्वानुपसुष्टुतैतु अदितिर्ह्यजनिष्ठदक्षया दुहिता तव तां देव अन्वजायन्त भद्रामृतबन्धवः अनन्तां विजयां शुद्धां शरण्यां शिवदां शुभां वियदाकारसंयुक्तां वीतिहोत्रसमन्विताम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं मन्त्रं कवयः शुद्धचेतसः ध्यायन्ति परमानन्दमयाः ज्ञानाम्बुराशयः वाङ्मया ब्रह्मभूस्तस्मात् अष्टवक्त्रसमन्वितम् सूर्यो वामश्रोत्रं बिन्दुः संयुक्ताष्टातृतीयकः नारायणेन सम्मिश्रो वाद्यश्चाधरयुक्तयः विच्छेनवार्णकोणः स्यात् महानन्दप्रदायकः एतेन सर्वसिद्धिः स्यात् एतन्मे निश्चयं ध्रुवम् हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामदुहां भजामि त्वां महादेवीं महाभयविनाशिनीं महादारिद्र्यशमनी महारूपा महोत्कटा अनन्ता त्वमलक्ष्या त्वम् एक सर्वत्र वर्तते मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविनाशिनीं नमामि भवभीतोऽहं संसारानवतारिणीं महादुर्गाणि तरामि महादेव्याः प्रसादतः महादेव्याः प्रसादतः। मार्कण्डेय उवाच यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। अस्ति गुह्यतमं विप्र सर्वलोकभूतोपकारकं देव्यास्तु कवचं पुण्यं त्रक्षुणुह्य महामुने। प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टकम्।
नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मने अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्ता शरणं गताः येस्तु भक्त्या स्मृता नूनं तेषां सिद्धिः प्रजायते प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना महेश्वरी वृषारूढा कौमारी शिखिवाहना ब्रह्मी हंस समारूढा सर्वाभरणभूषिता लक्ष्मीं पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नपशोभिताः दस्यन्ते रथमारूढा देव्यक्रोधसमाकुलाः शङ्खचक्रगदाशक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशुमेव च कुन्तायुधं त्रिशूलं च शार्यमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धरायं त्वायुधानिद्धं देहनां च हिताय वै नमस्तेस्तु महारौद्रे महाघोरे पराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यं रक्षतु माहेन्द्री आग्नेयमग्निदेवता दक्षिणेवतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षे वायुव्यं मृगवाहिनी उदीच्यां पातु कौबेरी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षे ततस्तादैष्णवी तथा एवं दश दिशो रक्षे चामुण्डा शववाहना जया मे जाग्रतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वेत दक्षिणे च पराजिता मालाधरी ललाटे च भ्रुवौ रक्षे द्वशंस्विनी त्रिनेत्रे च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोतयोर्द्वारवासिनी कपोला कालिका रक्षे कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्णे च चार्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशेषु चण्डिका घण्टिकां चत्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षे द्वांचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुद्धरी
నీలగ్రీవా మహికంఠే నలికాం నలకూబరీ స్కందయోః ఖడ్గిణీ రక్షే బాహుమే వజ్రధారిణీ హస్తయోర్దండినీ రక్షే అంబికా చాంగులీషు చ నఖాన్ శూలేశ్వరీ రక్షే కుక్షౌ రక్షే నలేశ్వరీ స్తనౌ రక్షేన్మహాదేవీ మనస్సోక వినాశినీ హృదయే లలితాదేవీ హృదరే శూలధారిణీ నాభౌ చ కామినీ రక్షే గుహ్యం గుహ్యేశ్వరీ తథా కట్యాం భగవతీ రక్షే జానునీ వింధ్యవాసినీ పూతనా కామికామేంఢం గుదే మహిషవాహినీ జంఘే మహాబలే రక్షే సర్వకామప్రదాయినీ గుల్ఫయోర్నారసింహీ చ పదపృష్ఠే మితౌజసీ పాదాంగులీషు శ్రీరక్షేత్ పాదాదస్థలవాసినీ నఖాన్ దంష్ట్రాన్ कराली च केशां चैवोर्ध्वकेशिनी रोमकूशेषु कौमारी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसा न्यस्तिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकलेश्वरी पद्मावती पद्मकोणे कपे चूडमणिस्तथा ज्वालामुखी नखज्वाला मभेद्या सर्वसिन्धिषु ज्वालामुखी नखज्वाला मभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्ष छायां चत्रीश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षन्मे धर्मचारिणी प्राणापानौ तदा बुद्धिं व्यानमुदानं च समानकं वज्रहस्ता च मे रक्षे नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यस्य कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षे पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मी भार्यां रक्षतु भैरवी बन्धानं सुपथा रक्षे मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मी विजया सर्वतस्थिता रक्षहीनां तु यत्पन्नां वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदीच्छत् शुभमात्मनः कवचेनावृते नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्नुते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वशराजितः निर्भयो जायते मर्त्यः सङ्ग्रामे वृपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतपुमान्
इदं तु देव्याः कवचं देवानामपि दुर्लभम् यः पठेत् प्रातरुत्थाय त्रिसन्ध्यं श्रद्धयान्विता दैवी कला भवेत् तस्य त्रैलोकेष्वपराजितः जीवेत् वर्षसहस्राङ्गमपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चापि कृत्रिमं चापि यद्विषम् अभिचारिणी सर्वाणि मन्त्रयन्त्राणि भूतले भूचरा केचराश्चैव जनाजाक्षोपदेशिकाः सहजाः कुलजामाला ढाकिनी शाकिनी तथा अन्तरिक्षचराघोरे ढाकिन्यश्च महाबलाः ग्रहभूता पिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसभेताళाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् कवचे हृदि संस्थिते मानोन्नतिभावेद्राज्ञे स्वेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सपसतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं दत्ते शशैलवनकाननम् तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादितः लभते परमं रूपं शिवेन सह मोदते शिवेन सह मोदते शिवेन सह मोदते न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो स चाह्वानं ध्यानं तदपि च न जाने स्तुतिकथाः न जाने मुद्रास्ते तदपि च न जाने विलपनं परं ज्ञाने माता स्वदनुसरणं कष्टहरणम् परं जाने माता स्वदनुसरणं कष्टहरणम् विधेरज्ञानेन द्रविण विरहेण लसतया विधेया शक्यत्वात् तव चरण योर्याच्युतिरभूत् तदेतच्छन्तव्यं जननि सकलोद्धारिणी शिवे कुपुत्रो जायते क्वचिदपि कुमाता न भवति जगन्मातार्मातस्तव चरण सेवा न रचिता न वा दत्तं देवी द्रविणमपि भूयस्तव मया तथापि त्वं स्नेहं मय निरुपमं यत्प्रकुरुषे कुपुत्रो जायते क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननि बहवः सन्ति शरणाः परं तेषां मध्ये विरलतरलोऽहं तव सुतः मदीयोऽयं त्यागः समुचितमिदनं नो तव शिवे कुपुत्रो जायते क्वचिदपि कुमता न भवति परित्यक्ता देवा विविधपरसेवाकुलतया मया पञ्चाशीतेरधिकमुपनीते तु वयसि
इदानीं नो मात स्तवयदि कृपा नापि भवता निरालम्बो लम्बोदरजननी कम्यामि शरणम् स्वपाको ज्वल्पाको भवति मधुपाको मगिरा स्वपाको जल्पाको भवति मधुपाको मगिरा निरान्तङ्को रङ्को विहरति चिरं कोटिकनकै तवापर्णे कर्णे विशति मनुवर्णे फलमिदं जनको जानीते जननि जपनीयं जपविदौ चित्राभस्मलेपो गरलमशनं दिक्ततरो जटाधारी कण्ठे भुजगपति हरि पशुपतिः कपालीभूतेशो भजति जगदीशैकपदवीं भवानी त्वत्प्राणिग्रहण परिपाटी फलमिदम् न मोक्षस्याकाङ्क्षा भवानी भवावाञ्छापि च न मे न विज्ञानेपेक्षा शशिमुख सुखे चापि न पुनः अतस्त्वायाचयेऽहं जननी जननं यातु मम वै मृडानि रुद्राणि शिव शिव भवानी तजपतुः नाराधितासि विधिना विविधोपचारैः किं रूक्षचिन्तनचयेन कृतं वचोभिः स्वामी त्वमेव यदि किञ्चन मय्यनाथे दत्से कृपामुचित अम्ब परं तदैव अपत्सुमग्नस्मरणं त्वदीयं करोमि दुर्गे करुणार्णवे शिवे नैतच्चट्टत्वं मम भावयेदाह क्षुधातीशार्ता जननीं स्मरन्ति जगदम्ब विचित्रमन्त्रं किं परिपूर्णा करुणास्ति चेन्मयी अपराध परम्परावृतं न हि माता समुपेक्षते सुतम् अपराध परम्परावृतं न हि माता समुपेक्षते सुतम् ॐ हेमपृख्यामिन्दुखण्डान्तमौलीं शङ्काभीष्टभीतिहस्तां त्रिनेत्रां हेमाब्जस्तां पीनवस्त्रां प्रसन्नां देवीं दुर्गां दिव्यरूपां नमामि अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुराः सापराधोऽस्मि शरणौ प्राप्तस्त्वां जगदम्बिके दुर्गे दुर्गप्रदेशेषु दुर्वाररिपुमर्दिनी मर्दयित्री रिपुणश्रीणां रक्षां कुरु नमोऽस्तु ते पदि देवालये दुर्गे अरण्ये पर्वते जले सर्वत्रोपगते दुर्गे दुर्गे रक्ष नमोऽस्तु ते दुःस्वप्ने दर्शने घोरे घोरे निष्पन्नबन्धने महोत्पाते च नरके दुर्गे रक्ष नमोऽस्तु ते व्याघ्रोरगवराहानि निर्हादिजनसङ्कटे
ब्रह्मविष्णुस्तु ते दुर्गे दुर्गे रक्ष नमोऽस्तु ते। केचरा मातरः सर्वं भूचराश्चातिरोहिताः ये त्वां समाश्रितास्त्वां दुर्गे रक्ष नमोऽस्तु ते। कंसासुरपुरे घोरे कृष्णरक्षणकारिणी रक्ष रक्ष सदा दुर्गे दुर्गे रक्ष नमोऽस्तु ते। अनिरुद्धस्य रुद्धस्य दुर्गे बाणपुरे पुरा वरदे त्वं महाघोरे दुर्गे रक्ष नमोऽस्तु ते। देवद्वारे नदीतीरे राजद्वारे च संकटे पर्वतारोहणे दुर्गे दुर्गे रक्ष नमोऽस्तु ते। दुर्गा पञ्जरमेतत्तु दुर्गासारसमाहितं पठनस्तारये दुर्गा नात्रा कार्या विचारणा। रुद्रबाला महादेवी क्षमा च परमेश्वरी अनन्ता विजया नित्या मातस्त्वमपराजिता मातस्त्वमपराजिता। अस्य श्रीदुर्गा वज्रपञ्जरकवचस्य नारद ऋषिः अनुष्टुप् दुर्गा देवता चतुर्वर्गसिद्ध्यर्थे विनियोगः। ओंकारो मे शिरः पातु ह्रीङ्कारः पातु बालकं धूं पातु वदनं दुर्गा जेयुता पातु चक्षुषी। नासिकां मे नमः पातु कर्णावष्टाक्षरी सदा। प्रणवो मे गलं पातु केशान् श्रीबीजमन्ततः। लज्जादन्तान् समाराक्षेत् जिह्वां दुर्गा सदावतु। ऐं नमः पातु वज्रान्ता ओष्ठौ गण्डौ नवाक्षरी। एकाक्षरी महाविद्या वक्षो रक्षतु सर्वदा। कूर्चाद्या विविधा विद्या बाहु मे परिरक्षतु। ॐ दुर्गे पातु जङ्घे द्वे दुर्गे रक्षतु जानुनी। द्वावूरू पातु युगलं रक्षणी स्वाहायान्विता। जय दुर्गा सदा पातु गुल्फे द्वे चण्डिकावतु। कटिं जाया सदा पातु नाभिं मे विजयीवतु। उदरं पातु मे कीर्तिः पृष्ठं प्रीतिः सदावतु। प्रभापादाङ्गुलीन् पातु श्रद्धा स्कन्धौ सदावतु। मेधाकराङ्गुलीन् सर्वान् नखरान् शुचिरेव च। शङ्खो गुह्यन्तु मे पायात् चक्रं लिङ्गं सदावतु। सर्वाङ्गं मे सदा पातु खड्गो रक्षतु सर्वतः। पाशौ मे विदिशः पातु दिशः पाशाङ्कुशौ मम। चापोदारान् शरपुत्रान् बन्धूं चापि सदावतु। इन्द्राद्याः पातु मे चित्रं वज्राद्यास्तु कुटुम्बकान्। दुर्गा मां पातु सर्वत्र जय दुर्गा च द्वारकान्। यज्ञदङ्गं महेशानि वर्जितं कवचेषु च।
तत्सर्वं रक्ष मे देवी पतिपुत्रान्विता सती पतिपुत्रान्विता सती। ॐ श्री दुर्गायै नमः। ॐ श्री दुर्गायै नमः। ॐ श्री दुर्गायै नमः।